ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पश्मान् भवति। महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी महादेवी महिमिति पुष्पोदकेन स्नापयामि। अर्पणम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणं। महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी महादेवी श्री उपलम्बदेव्यै नमः इति तुलसी बिल्वकाली महालक्ष्मी महासरस्वती स्वरूपिणी महादेवी श्री उपलम्बदेव्यै नमो नमः। नानाविध फलोदकेन पञ्चामृतेन नानाविध वस्तुरूपेण यथाशक्ति उपलम्बदेवता प्रीत्यर्थं सम्पूर्ण अनुग्रह कृपा कटाक्षा सिद्ध्यर्थं यथाशक्ति विशेष अभिषेक पूजामहं पूजां समर्पयामि। उपलम्ब।